येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टिपसंख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं ये वर्णाः सन्ति अक्षरसमाम्नाये निर्दिष्टाः तेषु वर्णेषु सन्ध्यक्षराः सन्ति। के? ए ऐ ओ औ इति खलु। तेषां यदा ह्रस्वविधानं भवति एकार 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 ओकार औकाराणां च ह्रस्ववर्णः नास्ति कश्चित्। अतः यदि तेषां ह्रस्वविधानं भवति तर्हि तेषां स्थाने किं स्यात् इति प्रश्नम् अधिकृत्य सूत्रकारः सूत्रं रचयति। ये च ह्रस्वादेशे इति। ततः पूर्वत्वेन काचित् पृष्ठभूमिः वर्तते, तां पश्यामः। एते एचः अवयवसमाहारवर्णाः इत्युक्ते तत्र ए ऐ इत्येतयोः पूर्वभागः अकारसमानाकृतिः वर्तते। तस्य स्थानं किं? कण्ठः। एकमात्राकालिकः मात्रात्मा। उत्तरस्तु इवर्णसमानाकृतिः मात्रात्मा तालव्यः। काशिकाकारः एवं मन्यते यत्र अयम् एकारे यः अकारः इकारश्च वर्तते सः साक्षात् अकारः नास्ति, साक्षात् इकारः नास्ति, अकारसमानाकृतिः कश्चित् वर्णः इति। तस्य स्थानमपि कण्ठस्थानकम् एव तस्य अकारस्य, परन्तु अकारः साक्षात् नास्ति, अकारसदृशः इति काशिकाकारस्य अभिप्रायः। अतः एवं वर्णयति सः। तत्र ए ऐ इत्येतयोः पूर्वभागः अकारसमानाकृतिः कण्ठ्यः मात्रात्मा, उत्तरस्तु इवर्णसमानाकृतिः मात्रात्मा तालव्यः इति। अतः शिक्षाकारेण किमुक्तम्? एदैतौ कण्ठतालु इत्युक्तं खलु। स्मर्यते वा? श्रूयते वा? आम् आं महोदय। एवमेव एकार ऐकारे तावत् अकारस्य इकारस्य च समाहारः वर्तते। एवमेव ओकारे औकारे च किं वर्तते? कयोः वर्णयोः समाहारः वर्तते? अकार उकारयोः इति। एवं तुल्यन्यायेन ओदौतौ कण्ठ्योष्ठौ इति उक्तम्। एवं वा? आम्। एवं च इदानीम् एकारे अकारः विद्यते, इकारश्च विद्यते। ओकारे अकारः विद्यते, उकारश्च विद्यते। इदानीं यदि एच् वर्णानां ह्रस्वः इति विधीयते इति मन्यामहे, ह्रस्वविधानम् अस्ति इति मन्यामहे। उदाहरणार्थं गोस्समीपम् उपगो इति अस्ति स्थितिः। इदं सम्पन्नं पदं नास्ति, इदानीं सम्पद्यमानं वर्तते। गोः समीपम् इति अव्ययीभावसमासः कृतः। उपगो इति स्थितिः वर्तते इदानीं। इदानीं प्रयोगार्हता नास्ति। इदानीम् अस्य गोस्त्रयोरुपसर्जनस्य इति सूत्रेण ह्रस्वः प्राप्नोति गो इति शब्दस्य। इदानीं गो इति शब्दस्य योऽयम् ओकारः विद्यते, गो शब्दे योऽयम् ओकारः, अस्य ओकारस्य एकमात्राकालिकः ओकारः अस्ति वा लोके? नास्ति। द्विमात्राकालिकः एवं त्रिमात्राकालिकः वर्तते, परन्तु एकमात्राकालिकः ओकारः नास्ति। एवम् एकारोऽपि नास्ति। एवं स्थिते उपगो इति स्थिते गोस्त्रियोरुपसर्जन यदि ह्रस्वः प्राप्नोति, ह्रस्वः कः भवेत्? ह्रस्वसंज्ञकाः वर्णाः कति सन्ति? अ
इ उ ऋ लृ एते वर्णाः ह्रस्वसंज्ञकाः सन्ति ते भवन्ति वा इति प्रश्नः आयाति येषु यतः ओकारस्य किं नास्ति ह्रस्वः नास्ति अतः ह्रस्वसंज्ञकः अकार इकार उकार ऋ लृ इति एते वर्णाः भवन्ति वा इति प्रश्नः आयाति एचः कीदृशाः सन्ति एचः अविद्यमानह्रस्वाः सन्ति येषां ह्रस्वः न विद्यते विधीयते च ह्रस्वः इति तदवयवः अकारः इकारः उकारो वा स्यात् एकारे अकारः अपि स्यात् इकार अपि स्यात् ओकारे अथवा औकारे च अकारोऽपि स्यात् ह्रस्वः उकारोऽपि स्यात् ह्रस्वः एवं वा स्थानेन्तरतमः इति उच्यते स्थानेन्तरतमः इति सूत्रेण अत्र व्यवस्था कल्पयितुं शक्यते वा एकारस्य ह्रस्वः विधीयते इदानीं स्थानेन्तरतमः इति आयाति स्थानं किमस्ति अत्र एकारे एकारे एकारः कण्ठतालु इदानीं कण्ठः अकारोऽपि ह्रस्वसंज्ञकः वर्तते तालुस्थानिकः इकारोऽपि वर्तते ह्रस्वसंज्ञकः इदानीम् अनयोर्मध्ये कः स्यात् अन्तरतमः खलु अकारोऽपि पर्यायेण भवति इकारोऽपि पर्यायेण स्यात् न इष्यते तथा उपग इति एकवारम् उपगु इति एकवारम् एवम् इष्यते वा न इष्यते खलु सर्वदा किम् इष्यते उपगु इत्येव इष्यते पर्यायेण अकारस्यापि प्रसङ्गः भवति उकारस्यापि प्रसङ्गः भवति एवं केवलं स्थानेन्तरतमः इति सूत्रेण अत्र व्यवस्था कल्पयितुं न शक्यते अतः इदं सूत्रम् आरब्धं सूत्रकारेण एच इघ्घस्वादेशे इति सूत्रं किमर्थम् आरब्धम् इति चेत् अत्र पर्यायेण अकारस्यापि आदेशे प्राप्ते नियमार्थं परिभाषासूत्रमिदम् आरभ्यते अत्र नियमः स्यात् अकारोऽपि भवति इकारोऽपि भवति एवं स्थिते इकार एव स्यात् अकारः न स्यात् इति आदेशनियमार्थं किं करोति परिभाषासूत्रं रचयति सूत्रकारः किं सूत्रमिदम् एच इघ्घस्वादेशे इति एचः स्थाने ह्रस्वादेशे किं भवति इग् भवति इक् इत्युक्ते इ उ ऋ लृ इ उ ऋ लृ इक् वर्णः कति सन्ति चत्वारि परन्तु स्थाने कथमस्ति एच् एचः ए ओ ऐ औ ए ओ ऐ औ एवम् आदेशः अपि इग् इति उच्यते इ उ ऋ लृ इति यथासङ्ख्यं भवति वा न भवेत् खलु प्राप्नोति खलु एवं एचः स्थाने ह्रस्वादेशे इक् भवति इत्युक्ते एकारस्य इकारः ओकारस्य उकारः पुनः ऐकारस्य ऋकारः औकारस्य लृकारः इति एवं स्यात् खलु एचः इक् इत्युक्ते यथासङ्ख्यम् इति क्रमेण एवं स्यात् परन्तु तथा इष्यते वा न इष्यते सूत्रे क्रियमाणे अपि यदि दोषः भवति तर्हि सूत्रस्य अकरणं वरं खलु अतः उच्यते इदं सूत्रं नियमसूत्रम् इत्युक्तं खलु आं सत्यं नियमकारी परिभाषा नियमं करोति नियमः इत्युक्ते कः विधिः पूर्वेण कृतः वर्तते तस्य विधेः नियमनं भवति सत्यं इदानीं विधिः केन भवति इति चेत् स्थानेन्तरतमः इत्यनेन भवति विधिः खलु एकवारम् एच् वर्णानां ह्रस्वः भवति इत्युक्ते तत्र आदौ किं सूत्रम् उपतिष्ठते
स्थानेऽन्तरतमः इति उपतिष्ठते। स्थानेऽन्तरतमः किं करोति? एज्वर्णानाम् अन्तरतमाः के सन्ति इति चेत् अकार इकार उकाराः सन्ति इति उच्यते। ऋलृवर्णौ तावत् त्यक्तौ भवतः अथवा हापितौ भवतः। इदानीं येषां प्राप्तिर्वर्तते तत्र नियमनं भवति इग्वर्णानामेव इति। प्राप्तिः केषां वर्तते? अकार इकार उकाराणामेव वर्तते। कुतः? स्थानेऽन्तरतमः इति सूत्रम् आदौ उपस्थितमेव वर्तते। उपस्थितं सत् तत्रापि अनियमे प्राप्ते इदं सूत्रम्। अवगतं वा? आम् आम्। एवम् एच इघ्रस्वादेशे आदितः पश्यामः पदविभागः। एचः का विभक्तिः अत्र? षष्ठी एकवचनम्। अनन्तरम् इक् प्रथम एकवचनम्। ह्रस्वादेशे सप्तमी एकवचनम्। अत्र टङ्कनदोषः। ह्रस्वः इति आदेशः ह्रस्वादेशः कर्मधारे तत्पुरुषः। ह्रस्वस्य आदेशः इति नास्ति। ह्रस्वः इति आदेशः ह्रस्वरूपः आदेशः इत्यर्थः। ह्रस्वादेशे समासः कः इति चेत् कर्मधारयः। ह्रस्वस्य आदेशः इति न चिन्तनीयम्। ह्रस्वरूपः आदेशः भवतु। एवं च इदानीं वृत्तिः का? एचः ह्रस्वादेशे कर्तव्ये इगेव ह्रस्वो भवति न अन्यः। एचः ह्रस्वादेशे कर्तव्ये इगेव। अत्र एव पदेन किं सूचयति वृत्तिकारः? अन्येन सूत्रेण इतोपि वर्णाः प्राप्ताः सन्ति इति। ह्रस्वसंज्ञकाः वर्णाः तत्र प्राप्ताः सन्ति इति सूचयति। तत्र नियमनं करोति इगेव। अन्यः वर्णः कः प्राप्तः आसीत् इति चेत् अकारः। स्थानेऽन्तरतमः इति नियमेन एकारस्य स्थाने अकारः इकारः एवं अकारः इकारः च एवं ओकारे अथवा औकारे च अकार उकारौ। एवं अ इ उ इति एतेषां वर्णानां समवस्थाने इगेव इक्संज्ञकाः इक्संज्ञकौ इकार उकारौ एव भवतः। स एव ह्रस्वो भवति न अन्यः। अन्यः नाम कः? अकारः। अन्यः अकारः न भवति। एचः ह्रस्वादेशे कर्तव्ये इगेव ह्रस्वो भवति नान्यः इति। अवगतं वा? आम्। सूत्रार्थः। इदानीम् उदाहरणानि पश्यामः। अतिरि इति एकम् उदाहरणम्। अतिरि तत्र रै इति प्रातिपदिकम्। रै इत्युक्ते धनम् इति। अतिरि इत्यस्य कः अर्थः? राजम् अतिक्रान्तं कुलम् इति अतिरिकुलम्। यत् कुलं धनम् अतिक्रान्तं वर्तते, जिसने धन को अतिक्रमण कर दिया है, यानी धन से ज्यादा कर दिया उसको, राजम अतिक्रांतम कुलम इति अतिरिकुलम। अयम अयम शब्दः अतिरि इति। अत्र अतिरि इति कथं सिद्ध्यति? अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति समासः प्राप्नोति। वार्तिकमेकं वर्तते अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति दृष्टं स्यात् समासप्रकरणे। इदानीम् अतिरि इति प्रातिपदिकम्। अतिसु रै अम् राजम् अतिक्रान्तं कुलम् इति। अतिसु रै अम् इति स्थिते समासः भवति अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन समासः। समासे जाते सुपो धातु प्रातिपदिकयोः इति सुपः लुग् भवति। कृत्तद्धितसमासाश्च इति प्रातिपदिकत्वे पुनः सुबुत्पत्तिर्भवति। अतिरै सु इति स्थिते ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वः प्राप्नोति। अतिरै इति स्थिते
ह्रस्वः नपुंसके विद्यमानस्य किं भवति प्रातिपदिकस्य ह्रस्वो भवति इति उच्यते अतिरै इति पदं नपुंसके विद्यमानं वर्तते कुतः इदम् अतिरै इति पदं कुलस्य विशेषकमस्ति कुलम् इति नपुंसकलिङ्गस्य पदस्य विशेषणपदम् अतिरि अतः अतिरै इति नपुंसके विद्यमानं वर्तते नपुंसके विद्यते नपुंसके विद्यमानस्य किं भवति प्रातिपदिकस्य ह्रस्वो भवति इति उच्यते ह्रस्वो नपुंसके प्रातिपदिकस्य इति इदानीं ह्रस्वः प्राप्नोति कस्य ऐकारस्य ऐकारः एज् वर्णः एज् वर्णस्य ह्रस्वः भवति इत्युक्ते स्थानेन्तरतमः इति सूत्रेण अकार इकारौ प्राप्येते अत्र नियमनं करोति एच इघ्रस्वादेशे एचः ह्रस्वादेशे इगेव स्यात् नान्यः इति रै इत्यस्य स्थाने किं भवति इदानीम् अतिरि इति भवति तदनन्तरं सुमोरंसकात् इति सोः लुग् भवति अतिरु अतिरि इति रूपम् अवगतं वा आम् एवम् अतिरिकुलम् अतिरिकुलम् इत्युक्ते रायम् अतिक्रान्तं कुलम् इत्यर्थः एवम् अतिनु अतिनु इत्यस्य कः अर्थः नावम् अतिक्रान्तं कुलम् अतिनुकुलम् नावं नाम नावं नौ बोट् नौका नौका अतिनुकुलं नावम् अतिक्रान्तं कुलं महोदय नावम् अतिक्रान्तं कुलम् इत्युक्ते यत् कुलं नावम् अतिक्रान्तं नाम पूर्वं ते नाविकाः आसन् इदानीं ते इदानीं तु धनिकाः इति इदानीं त्यक्तवन्तः ते अतः बहु विचित्र शब्दः नौकाकर्म तेषां नास्ति इति एवं अतिनुकुलम् एवं सन्ति खलु जनाः पूर्वं यदा तेषां वृत्तिः तथा आसीत् इदानीं तेषां तथा वृत्तिः नास्ति तादृशाः बहवः सन्ति खलु वृत्तिकाः जनाः आसन् इदानीं तद्वृत्तिकाः जनाः न सन्ति खलु ते सर्वम् अतिक्रान्तः राजकुमार एवम् अस्तु अवगतं वा अग्रे एवम् अन्यानि उदाहरणे उपगु यथा पूर्वं दृष्टं गो समीपम् इति उपगु अत्र समासः कः उपगु इत्यत्र कः समासः अव्ययीभावसमासः अव्ययीभावसमासः गो समीपम् इति अव्ययीभावसमासः अव्ययं विभक्ति इति सूत्रेण समासः भवति समासाश्रयाणि कार्याणि सुपां लुक् भवति इत्यादि सर्वं तदनन्तरम् उपगोसु इति स्थितिः उपगोसु इति स्थिते किं भवति गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वं प्राप्नोति उपसर्जनस्य उपसर्जनो नाम अप्रधानः इति अव्ययीभावसमासे किं पदं प्रधानं भवति पूर्वपदम् पूर्वपदम् इत्युक्ते गो इति पदं यत् उत्तरपदं वर्तते तत् अप्रधानं वर्तते खलु सत्यम् अतः उपसर्जनम् इति संज्ञा तस्य उपसर्जनस्य गो शब्दस्य किं भवति ह्रस्वो भवति एवं च इदानीम् ओकारस्य ह्रस्वे प्राप्ते स्थानेन्तरतमः इति सूत्रेण अकार उकारौ प्राप्नुतः तत्र नियमनं भवति इगेव इत्युक्ते उकारः एव इति एचे ह्रस्वादेशे इति इगेव ह्रस्वः इत्युक्ते उकार एव भवति उपगु सु अव्यादाप्सुपः इति सुपां लुक् भवति उपगु इति रूपम् अवगतं वा आम् इदानीम् एचः किम् इदानीम् अस्मिन् सूत्रे इघ्रस्वादेशे इति
वदामश्चेत् तर्हि अस्मिन् सूत्रे एचः इति पदं नास्ति इति चेत् किं भवति? इग् ह्रस्वादेशे ह्रस्वादेशे पदकृत्यमस्ति वा? हा? पदकृत्यमस्ति वा? एवम् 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 यदि अस्मिन् सूत्रे इदं पदं नास्ति इति मन्यामहे, एचः इति पदं नास्ति, तदा किं भवति? इग् ह्रस्वादेशे इति सूत्रं खलु? एचः इति पदं नास्ति, इग् ह्रस्वादेशे इत्युक्ते यत्र यत्र ह्रस्वादेशो भवति, ह्रस्वः विधीयते, तत्र सर्वत्र इग्वर्णाः भवन्ति इति उच्यते। वस्तुतः यत्र यत्र ह्रस्वविधानं भवति तत्र तत्र सर्वत्र का परिभाषा उपतिष्ठते? अच् परिभाषा उपतिष्ठते खलु? यत्र यत्र ह्रस्वदीर्घप्लुतशब्दैः यत्र अच् विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति वृत्तिः स्मर्यते वा? तं सूत्रं बाधित्वा इदं सूत्रं प्रवर्तेत। यत्र यत्र ह्रस्वः भवति तत्र सर्वत्र इग् भवति। अतिखट्वः इति एकम् उदाहरणं। यदि एचः इति पदं नास्ति, ह्रस्वादेशे कर्तव्ये इगेव भवति इति इदं सूत्रं सर्वत्र ह्रस्वविधान स्थलेषु इदं गच्छति इति मन्यामहे, प्रवृत्तं भवति इति मन्यामहे। तदा किं भवति? अतिखट्वः। अतिखट्वः नाम खट्वाम् अतिक्रान्तः। यः खट्वाम् अतिक्रान्तः सः अतिखट्वः। इदानीं खट्वा इति आकारान्तं पदं खलु? खट्वा इति आकारान्तं पदम्। आकारस्य इदानीं ह्रस्वोनुपुंसके प्रातिपदिकस्य इति सूत्रेण वा? खट्वाम् अतिक्रान्तः ह्रस्वोनुपुंसके प्रातिपदिकस्य इति सूत्रेण यदा ह्रस्वः भवति तदा किं भवति? एच इग्ह्रस्वादेशे इति सूत्रे एचः इति पदं नास्ति, ह्रस्वादेशे कर्तव्ये इगेव भवति इति कृत्वा नूतनं विधायकं स्यात्। इदं नियमसूत्रं न भवति, अपि तु विधायकं सूत्रं स्यात्। ह्रस्वादेशे कर्तव्ये इग्वर्णाः भवन्ति, आकारस्य ह्रस्वे कर्तव्ये इग्वर्णः उपतिष्ठते इति कृत्वा इदं सूत्रं प्रवृत्तं स्यात्। अत्र ह्रस्वः न एज् वर्णस्य अपि तु आकारस्य अथवा अवर्णस्य। एचः इति पदं सूत्रे आवश्यकं, नो चेत् इदं सूत्रम् अतिखट्वः इत्यत्रापि इदम् उपस्थितं स्यात्। इदानीम् एचः इति पदम् अस्ति, अतः अस्य उपस्थितिः अतिखट्वः इत्यत्र अस्मिन् प्रसङ्गे न भवति। अवगतं वा? न अवगतम्। एचः इति कथं विधायकं सूत्रं अस्ति, कथं नियमः? इदानीम् एचः ह्रस्वादेशे, एचः इग् ह्रस्वादेशे इति सूत्रं वर्तते। अस्मिन् सूत्रे एचः इति पदं नास्ति इति मन्यामहे, केवलम् इग् ह्रस्वादेशे इति वर्तते। ह्रस्वादेशे कर्तव्ये इग्वर्णाः भवन्ति। ह्रस्वादेशः कस्य भवति? ह्रस्वादेशो नाम इग्वर्णः उपतिष्ठते इत्यर्थः। यत्र यत्र ह्रस्वविधानं भवति तत्र सर्वत्र इक् पदम् उपतिष्ठते। इदं सूत्रम् इदानीं किं भवति? अचश्च इति सूत्रस्य अपवादसूत्रं भवति। अचश्च सूत्रं किं करोति? अचः इति षष्ठ्यन्तं पदम् उपस्थापयति खलु? आम्, सत्यम्। इदं सूत्रं किं करिष्यति? यत्र यत्र ह्रस्वादेशो भवति तत्र इक् भवति, इक् भवति, इक् भवति इति विधिसूत्रं भवति। विधिसूत्रं सत् किं कारयति? यत्र यत्र ह्रस्वविधानं तत्र इक् पदस्य उपस्थापनं करोति। इग्वर्णः ह्रस्वादेशो भवति, इग्वर्णः ह्रस्वादेशेन इग्वर्णः प्रयोक्तव्यः इति कृत्वा तत्र अतिखट्वा इत्यत्रापि इग्वर्णानाम् आदेशं कारयति। यतः अत्र अचः इति पदम् अस्ति सूत्रे, अतः इदं सूत्रं तत्र न प्रवर्तते। यत्र एचः ह्रस्वादेशः भवति, एचः ह्रस्वादेशे कर्तव्ये इग्वर्णाः भवन्ति। अन्येषां ह्रस्वादेशे कर्तव्ये इदं सूत्रं न प्रवर्तते। विषयस्यापि नियमनम् अस्ति अत्र। एज्वर्णानाम् एव प्रसङ्गे इदं सूत्रं प्रवर्तते, अन्यवर्णानां ह्रस्वादेशे कर्तव्ये इदं सूत्रं न इति।
अवगतं वा? आम्। अतिखट्वः। एवं मालाम् अतिक्रान्तः इति अतिमालः। अत्रापि इदं सूत्रं न गच्छति। अत्रापि माला इति आकारान्तं पदम्। एचः ह्रस्वादेशः नास्ति, एज् वर्णस्य ह्रस्वादेशः नास्ति इति कृत्वा माला इत्यत्रापि न गच्छति। ह्रस्वादेशे इति किं? यदि इदं सूत्रे, अस्मिन् सूत्रे ह्रस्वादेशः इति पदं नास्ति, एचः इग् भवति इति उच्यते। एचः स्थाने इग् वर्णः भवति कदा? यदा कदा वा भवति, अथवा सर्वदा भवति। एवं सर्वत्र अतिक्रान्तं भवति इदं सूत्रम् यदि ह्रस्वादेशः इति पदं न स्यात्। कुत्र? उदाहरणार्थं हे देवदत्त इति वर्तते। हे देवदत्त इति एकं सम्बोधनं पदम्। अत्र किं भवति? दे इति देवदत्तस्य योऽयम् एकारः वर्तते, अत्र ह्रस्वविधानं नास्ति, अपि तु अत्र प्लुतः विधीयते। केन सूत्रेण पश्यामः? गुरोः अनृतो अनन्तस्यापि एकैकस्य प्राचाम् इति सूत्रेण एचः प्लुते कर्तव्ये इक् न भवति। इदानीं गुरोरनृतो अनन्तस्यापि एकैकस्य प्राचाम् इति सूत्रेण दूराद्धूते अनेन सूत्रेण अत्र प्लुतः विधीयते। देवदत्तस्य आह्वानं क्रियते दूरात्, दूरतः देवदत्तस्य सम्बोधनं क्रियते, हे देवदत्त आगच्छ इति। सः दूरे तिष्ठति देवदत्तः। यदा तम् आह्वानं कुर्वन्ति तदा हे इति प्लुतिं कारयन्ति, प्लुतेः उच्चारणं भवति। प्लुते कर्तव्ये इदानीम् एकारस्य प्लुतः विधीयते। अत्र देवदत्त इत्यस्मिन् पदे गुरुसंज्ञकाः वर्णाः कति सन्ति? द्वौ स्तः। के? कौ तौ? एकारः, अन्यः दकारः, तकारपूर्वक संयोगे गुरु तकारद्वयपूर्वकः दकारः। तो दे अन्यः दकारोत्तरः अकारः, एतौ द्वौ तावत् गुरुसंज्ञकौ स्तः। अनयोः पर्यायेण प्लुतिर्भवति इति उच्यते। अथवा एवमपि आहूतुं शक्यते, देवदत्त इति अथवा देवदत्त इत्यपि वक्तुं शक्यते। एवं क्रमः। गुरोः अनृतः अनन्तस्यापि एकैकस्य प्राचाम् इति कृत्वा तत्र दे इति एकारस्य यदा प्लुतविधानं भवति तदा एच इघ्रस्वादेशे इति सूत्रं न गच्छति। कुतः? अत्र ह्रस्वविधानं नास्ति, अत्र प्लुतविधानं भवति। वर्णानां स्थाने आदेशः अस्ति, परन्तु अयम् आदेशः ह्रस्वसंज्ञकः नास्ति, ह्रस्वादेशः नास्ति, अपि तु प्लुतादेशः। प्लुतादेशे कर्तव्ये इदं सूत्रं न गच्छति। अवगतं वा? देवदत्त इत्यत्र गुरोः अनृतो अनन्तस्यापि एकैकस्य प्राचामिति एचः प्लुते कर्तव्ये इग् न भवति। इदम् एकं प्रयोजनम्। अस्मिन्नेव उदाहरणे अपरमेकं प्रयोजनं वर्तते। आमन्त्रितस्य च इति आद्युदात्ते कर्तव्ये इग् न भवति। इदम् आमन्त्रितम् अपि वर्तते। आमन्त्रितम् इति संज्ञा वर्तते अस्य, स्मर्यते वा? एकवचनं सम्बुद्धिः, स्मर्यते वा? एकवचनं सम्बुद्धिः षष्ठी शेषे न सूत्रक्रमः कः? प्रथमाविधायकं सूत्रं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे सम्बोधने च सामन्त्रितं। सामन्त्रितं स्मर्यते वा? तत्र द्वितीयाध्यायस्य तृतीये पादे इदं सूत्रं वर्तते। पश्यन्तु, अवलोकयन्तु एकवारं।
द्वितीयाध्यायस्य तृतीये पादे इदं सूत्रं वर्तते। 48तमं सूत्रम् 48 2 3 48 सामन्त्रितं। लब्धं वा? आम्। संबोधनस्य आमन्त्रितम् इति संज्ञा वर्तते। हाँ, आमन्त्रितस्य च यदि एकवचनं वर्तते तस्य सम्बुद्धिः इति संज्ञा। अवगतं वा? संबोधने च प्रथमा विभक्तिर्भवति, तस्य आमन्त्रितम् इति संज्ञा भवति, तत्र एकवचनस्य सम्बुद्धिः इति संज्ञा भवति। अवगतं वा? एकवारं वदतु। प्रथमा विभक्तिः कुत्र भवति? संबोधने कर्तव्ये प्रथमा विभक्तिर्भवति। संबोधने च तदनन्तरं सामन्त्रितं, तस्य आमन्त्रितम् इति संज्ञा भवति। पुनः तस्य एकवचनस्य सम्बुद्ध्यर्थकस्य एकवचनस्य सम्बुद्धि इति संज्ञा भवति। संबोधन एकवचनस्य सम्बुद्धि इति संज्ञा, संबोधनस्य आमन्त्रितम् इति संज्ञा वर्तते। अवगतं वा? इदानीं वचनस्यापि आमन्त्रितसंज्ञा अस्ति वा? सम्पूर्णस्य सम्बोधनम् इति यदस्ति, एकवचनं द्विवचनं बहुवचनं, अस्तु अस्तु, त्रयाणामपि आमन्त्रितम् इति संज्ञा वर्तते। तत्र एकवचनस्य सम्बुद्धिः इति संज्ञा। इदानीं षष्ठाध्यायस्य प्रथमपादस्य उपचरमं सूत्रं पश्यन्तु। षष्ठाध्यायस्य प्रथमपादस्य अन्ते एकं सूत्रं वर्तते। न, अन्ते नास्ति, क्षम्यताम्। समासस्य इति अन्तिमसूत्रं। समासस्य तत्र पूर्वम् एकं सूत्रं वर्तते, आमन्त्रितस्य च इति। कुत्र अस्ति? 195 लब्धं वा? आम्। तत्र तस्मात् पूर्वतनं सूत्रं इनित्यादिर्नित्यम् इति सूत्रम् आदिः इति अनुवर्तते। आदिः तत्रैव 155तमं सूत्रं कर्षात्वतो घयोन्त उदात्तः इति सूत्रं लब्धं वा? कर्षात्वतो घयोन्त 156 वा? हा, तत्र तस्मात् सूत्रात् उदात्तः इति पदम् अनुवर्तते। इनित्यादिर्नित्यम् इति सूत्रतः आदिः इति पदम् अनुवर्तते। आमन्त्रितस्य च इति सूत्रम्। आमन्त्रितस्य आदिः उदात्तो भवति इति सूत्रम्। अवगतं वा? इदानीम् आमन्त्रितं किं? देवदत्त इति आमन्त्रितं खलु? देवदत्त इति आमन्त्रितम्। अस्य आमन्त्रितस्य आदिः कः? दे, एकारः। स्वरविषये आदिः इत्युक्ते अच्वर्णः एव। एकारः आदिवर्णः। तस्य किं भवति? उदात्तो भवति। इदानीम् एचः किं विधीयते? एचः स्थाने किं विधीयते? एचः उदात्तत्वं विधीयते खलु? एवं वा? आम्। पूर्वतनसूत्रे पूर्वतनप्रयोगे तावत् अत्र प्लुतविधानम् अस्ति। एवम् अत्र दे इति एकारस्य इदानीम् उदात्तविधानं क्रियते। उदात्ते कर्तव्ये यदि इदं सूत्रे अस्मिन् सूत्रे ह्रस्वादेशे इति पदं नास्ति इति मन्यामहे। एचः इग् भवति इति उच्यते। एचः स्थाने यदा यदा यत्किमपि आदेशो भवति तत्र सर्वत्र इग्वर्णाः उपतिष्ठन्ते इति सूत्रार्थः स्यात्। एचः यत्किमपि कुर्वन्ति, एचः स्थाने यत्किमपि अथवा यः कोऽपि आदेशो भवति तत्र सर्वदा इग्वर्णाः भवन्ति इति उच्यते। तर्हि ह्रस्वादेशे कर्तव्येपि इग्वर्णाः, प्लुतादेशे कर्तव्ये अपि इग्वर्णाः,
उदात्तादेशे कर्तव्येपि इग्वर्णाः स्यात्। एवं सर्वत्र अतिप्रसक्तं स्यात् इदं सूत्रम्। अतः नियमनार्थं ह्रस्वादेशे इति पदं योजयति सूत्रकारः। तेन किं भवति, अत्र देवदत्त इत्यत्र आमन्त्रितस्य च इति सूत्रेण उदात्ते कर्तव्ये, एचः उदात्ते कर्तव्ये इदं सूत्रं न गच्छति। अवगतं वा? आम्। उदात्ते कृते दे इति उदात्तः जातः। उदात्ते कृते किं भवति? व द त इति त्रयः अकाराः सन्ति खलु। एतेषां सर्वेषाम् अनुदात्तत्वं भवति। उदात्तं पदमेकवर्जं किमति अनुदात्तं पदमेकवर्जं क्षम्यताम्, अनुदात्तं पदमेकवर्जम् इति सूत्रेण एकं वर्जम्, अत्र उदात्तम् एकं वर्जं सर्वम् अनुदात्तं भवति इति उच्यते। उदात्तस्य अनन्तरम् एतेषां वकार अकार तकारोत्तर अकाराणां किं भवति? अनुदात्तता विधीयते। अनुदात्ते कृते किं भवति? उदात्तात् अनुदात्तस्य स्वरितः इति अस्य स्वरितत्वं भवति। वकारोत्तरः अकारः स्वरितगुणयुक्तो भवति। तदनन्तरम् एतौ द्वौ अनुदात्तौ स्तः खलु, तेषां किं भवति? स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रेण एकश्रुतिर्भवति। न उदात्तः न अनुदात्तश्च। एवं च दे इत्यत्र उदात्तः, व इत्यत्र स्वरितः, दकारोत्तरः अकारः तकारोत्तरश्च अकारः एकश्रुतिः, तयोः एकश्रुतिः। अवगतं वा? एकश्रुति नाम एकश्रुतिर्नाम स्वरराहित्यम् इति। अस्तु। न उदात्तः न च अनुदात्तः नापि स्वरितः। व में स्वरित कैसा है? स्वरित अनुदात जो है वो स्वरित हो गया। देवदत्तः देवदत्त इति, व इति उदातो स्वरितो भवति। देवदत्त। कौन सा सूत्र से? उदात्तात् अनुदात्तस्य स्वरितः। उदात्तः कुत्र अस्ति? दे इत्यत्र अस्ति उदात्तः। उदात्तस्य अनन्तरम् अत्र सर्वत्र अनुदात्तः। तस्य आदौ विद्यमानस्य अनुदात्तस्य स्वरितता भवति। स्वरिते कृते अवशिष्टानाम् अनुदात्तानाम् एकश्रुतिर्भवति। एकश्रुतिर् इत्युक्ते एकश्रुति इत्युक्ते स्वरराहित्यम् इत्यर्थः। न उदात्तः नापि अनुदात्तः। एवं ये जो पहले एग्जाम्पल ये समझ में नहीं है, गुरोरनृतो नन्त्यस्यापि। हाँ, एक सूत्र है गुरोः अनृतः, जो ऋकार नहीं है, जो गुरु संज्ञक है, और जो अंत्य में नहीं है। गुरोः अनृतः अनन्त्य, तस्य एकैकस्यापि प्राचामाचार्याणां मतेन प्लुतिर्भवति इति सूत्रम्। प्लुत, ओके। प्लुत होता है। प्लुत किसको होता है? जो ऋकार नहीं है ऐसा जो गुरु है, और जो अंत में नहीं है ऐसा जो गुरु जो अंत में नहीं है, जो ऋकार भी नहीं है, ऐसा जो गुरु है, वो अगर कितने भी हो एक पद में, उन सभी गुरुओं को पर्याय से प्लुत का विधान होता है। हाँ। अब जैसे देवदत्त इस पद में कितने गुरु संज्ञक है? एक दो है, दो अक्षर है, दो अक्षर हैं जो गुरु संज्ञक है, जो ऋकार नहीं है और जो अंत में भी नहीं है ना। तो उन दोनों को पर्याय से प्लुत संज्ञा होगा, प्लुत का विधान होगा। तो देवदत्त ये भी साधु है, और दूसरा देवदत्त ये भी साधु है। हमारे इस सूत्र में देवदत्त जो दकार को जो प्लुत करते हैं उसका कोई प्रयोजन नहीं है, जो हम प्रत्युदाहरण देख रहे हैं। तो इसमें प्रत्युदाहरण का विषय तो यही है, जो एच के स्थान में ह्रस्वादेश,
एचः इघ्रस्वादेशे, इस सूत्र में ह्रस्वादेश का विधान एचों का नहीं हो रहा है, यहाँ तो प्लुत का विधान हो रहा है एच के स्थान में। अगर इस सूत्र में ह्रस्वादेशे इस पद का उच्चारण नहीं करते, इस सूत्र का पाठ नहीं करते, तो ये सूत्र सर्वत्र अति प्रसक्त होगा। ह्रस्वादेश की कर्तव्य, ह्रस्वादेश के करने में भी ये सूत्र प्रवृत्त हो जाएगा, प्लुतादेश करने में भी ये सूत्र का प्रवृत्त हो जाएगा, जो कि नहीं है। केवल ह्रस्वादेश विधान में ही इस सूत्र का प्रवेश चाहते हैं। ओके ओके, न केवल प्लुतादेश, एक उसी में एक और उदाहरण, एक और प्रयोजन दर्शाया न्यासकारों ने। उन्होंने बताया कि केवल इतना ही नहीं, अपितु ये आमंत्रितस्य च, ये जो आद्युदात करते हैं उसमें भी ये सूत्र प्रवृत्त नहीं होगा। अवगतं वा? आम्। इदं सूत्रं तत्र सम्पन्नं भवति एच इघ्रस्वादेशे। इत्युक्ते आदौ एचः स्थाने ह्रस्वविधानं, तदनन्तरं स्थानेऽन्तरतमः इत्यस्य उपस्थानं, स्थानेऽन्तरतमः इति सूत्रेण येषाम् आदेशः भवति तत्र नियमनम् अनेन सूत्रेण एच इघ्रस्वादेशे। अयं क्रमः। स्टेप 1 आदेश विधानं, ह्रस्वादेश विधानं। स्टेप 2 स्थानेऽन्तरतमः। स्टेप 3 एच इघ्रस्वादेश। यदि मध्ये स्थानेऽन्तरतमः इति सूत्रं न योजयामः तर्हि यथासङ्ख्यमनुदेशसमानाम् इति सूत्रेण एचः स्थाने इग्वर्णाः इति कृत्वा इकार उकार ऋकार लृकाराः इति एवम् आदेशाः भवन्ति। अतिप्रसङ्गः। अवगतं वा? आम्। अनिष्टप्रसङ्गः, न केवलम् अतिप्रसङ्गः, अनिष्टप्रसङ्गः। अतः इदम् अवधेयम्। एचैकस्वादेशे सूत्रं स्थानेऽन्तरतमः इति सूत्रे प्रवृत्ते सति भवति। तस्य प्रवृत्त्यनन्तरं तेनापि अनियमः कृतः इति कृत्वा अनेन सूत्रेण पुनः नियमनं भवति। अकारस्यापि प्रसक्तिर्भवति स्थानेऽन्तरतमः इति सूत्रेण। व्यवस्थां दृष्ट्वा एच इघ्रस्वादेशे इति प्रवर्तते। अवगतं वा? आम्। इदानीं षष्ठी स्थाने योगा इति सूत्रम्। समासः कः? स्थाने योगा इति। स्थाने योगा इत्यत्र समासः अस्ति वा? अलुक् अस्ति वा? सत्यं। योगः इत्यस्य कः अर्थः? सम्बन्धः इति। सम्बन्धः। योगशब्दस्य सम्बन्धः। स्थानशब्दस्य स्थाने योगः अस्याः इति। स्थाने योगः अथवा स्थानेन योगः अस्याः इति वा। निपातनेन अत्र तृतीयायाः स्थाने स्थाने इति पदम्, अथवा अलुप् स्थाने योगः एवम् अलुक् समासः भवतु। इदानीं वृत्तिं पश्यामः। परिभाषेयं योगनियमार्थ। योगनियमार्थ नाम योगशब्दस्य कः अर्थः? सम्बन्धः इत्युक्तम्। योगशब्दस्य सम्बन्धः इत्युक्तं पूर्वं। परिभाषासूत्रमिदं किं करोति? परिभाषा इत्युक्ते नियमनं करोति। किं नियमयति इति चेत् योगनियमं करोति। योग इत्युक्ते सम्बन्धनियमं। षष्ठी विभक्तेः सम्बन्धः अर्थः इति तु लोके विदितः एव खलु। यत्र यत्र षष्ठी विभक्तेः उच्चारणं, षष्ठी विभक्तेः उच्चारणं भवति तत्र सर्वत्र सम्बन्धः कश्चित् वर्तते, सम्बन्धः कश्चित् वर्तते इति तु गम्यते। तत्र सम्बन्धस्य नियमनं कर्तुम् इदं सूत्रं। परिभाषेयं योगनियमार्थः। इह शास्त्रे
या षष्ठी अनियतयोगा श्रूयते अनियत नियत इत्युक्ते नियमेन नियमसम्बन्धवती इति अर्थः नियतयोग अनियतयोग इत्युक्ते नियम अनियतसम्बन्धः। अनियतसम्बन्ध इत्यर्थः अनियतसम्बन्ध अनियतयोगा श्रूयते सा स्थाने योगा इति भवति स्थाने योगा एव भवति न अन्ययोगा इह शास्त्रे या षष्ठी अनियतयोगा श्रूयते सा स्थाने योगा एव भवति नान्ययोगा उदाहरणार्थम् अस्तेर्भूः इति उच्यते श्रुतं वा अस्तेर्भूः इति आम् किं करोति अस् इत्यस्य स्थाने भू इति आदेशः करोति कदा भवति आर्धधातुके परे वा आर्धधातुके विषये आर्धधातुकविषये असधातोः भू इति आदेशः भवति उदाहरणं भविता भवितारो भवितारः असधातोः लुट् लकारः यदा भवति तदा भविता भवितारो भवितारः इति रूपं भवति तस्य अस्ता अस्तारो अस्तारः इति न भवति अत्र भविता इति रूपं भवति तस्य एवं अत्र अस्तेः भूः इति उच्यते इदानीम् अस्तेः इत्यत्र या षष्ठी विभक्ति वर्तते तस्याः कः अर्थः सम्बन्धः कश्चित् अर्थः खलु षष्ठी इत्युक्ते सम्बन्धः कश्चित् वर्तते इति कीदृशः सम्बन्धः स्वस्वामिभावसम्बन्धो वा जन्यजनकभावसम्बन्धो वा अवयव अवयविभावसम्बन्धो वा एवं कः सम्बन्धः इति चेत् कोऽपि सम्बन्धः अत्र नियता नास्ति खलु येषु सम्बन्धेषु स्थान्यादेशभावसम्बन्धोऽपि वर्तते लोके स्थान्यादेशभावसम्बन्धोऽपि वर्तते परं नियतः नास्ति अत्र अस् इति धातोः विषये भूः इति उच्यते अस् धातु अस्तेः भूश्च अनयोर्मध्ये कः सम्बन्धः इति चेत् स्फुटतया वक्तुं न शक्यते अतः इदं सूत्रं स्थाने योगा एव भवति इति वस्तुतः इदं सूत्रं कुत्र महाभाष्ये इदं सूत्रं प्रत्याख्यातं वर्तते प्रत्याख्यातं नाम अनुपयुक्तमिदं मास्तु इदं सूत्रम् इति किमर्थम् इति चेत् यथा अन्ये सम्बन्धाः सन्ति जन्यजनकभावादयः एवं स्थान्यादेशभावसम्बन्धः इति कश्चित् वर्तते शब्दानां विषये यदि तत्र षष्ठीविभक्तिर्भवति तर्हि अन्यः सम्बन्धः कः स्यात् आदेशः स्थान्यादेशभावसम्बन्धात् व्यतिरिक्तः अन्यः सम्बन्धः उपस्थितुं शक्यते अत्र केवलं तत्र स्थान्यादेशभावसम्बन्धः एव उपस्थितं भवति अतः इदं सूत्रम् आपेक्षते इति कृत्वा अस्य सूत्रस्य प्रत्याख्यानं करोति महाभाष्यकारः महाभाष्ये इदं सूत्रं प्रत्याख्यातं वर्तते परन्तु सूत्रं प्रत्याख्यातम् इति कृत्वा अष्टाध्यायीसूत्रात् पाठादपि अस्य सूत्रस्य निस्सरणं कर्तुं न शक्यते खलु प्रत्याख्यातं नाम किम् प्रत्याख्यातं सूत्रं नाम किम् इत्युक्ते ये अत्यन्तं प्रचरबुद्धिजनाः सन्ति ये बालाः प्रचरबुद्धयः सन्ति तेषां कृते तत् सूत्रं मास्तु ये अस्मदृशाः ये सन्ति बालाः अल्पज्ञाः सन्ति मन्दमतयः तेषां कृते इदं सूत्रं स्पष्टार्थम् Hello, this sutra is not required. For those who are extremely bright, तेषां कृते इदं मास्तु इति वदति परन्तु स्पष्टार्थम् अथवा स्पष्टप्रतिपत्त्यर्थम् अस्मिन् शास्त्रे षष्ठीविभक्तिः या भवति अत्र तत्रापि अनियतयोगा षष्ठी या श्रूयते यत्र अवयव अवयविभावसम्बन्धः अथवा अन्यः सम्बन्धः न श्रूयते केवलं षष्ठीविभक्तिः वर्तते सम्बन्धः कः इति निर्णयः नास्ति तत्रैव इदं सूत्रं प्रवर्तते इति केषां कृते अपेक्षितं
इति चेत् ये मन्दमतयः सन्ति तेषां कृते, ये तीक्ष्णबुद्धिजनाः सन्ति तेषां कृते इदं सूत्रं मास्तु, ते स्थान्यादेशभावं सम्बन्धं कल्पयन्ति। बालानां सुखबोधाय इति। एवम् एवम् एवं स्पष्टप्रतिपत्त्यर्थं तत्र स्पष्टता स्यात् इत्येवम् अर्थम्। अवगतं वा? आम्। यः शास्त्रे या षष्ठी अनेतयोगा श्रूयते सा स्थाने योगा एव भवति न अन्ययोगा इति। इदानीं षष्ठ्यर्थः रामः दशरथस्य पुत्रः, अत्र कः षष्ठ्यर्थः? सम्बन्धः। कीदृशः सम्बन्धः? अत्र जन्यजनकभावः सम्बन्धः, जन्यजनकभावः खलु? रामः आम्। जन्यः, दशरथः जनकः। दशरथस्य पुत्रः इत्यत्र दशरथः जनकः, रामः जन्यः इति कृत्वा अनयोर्मध्ये सम्बन्धः जन्यजनकभावसम्बन्धः, स एव षष्ठ्याः अर्थः, खलु? वृक्षस्य शाखा इत्यत्र अवयव अवयवी, सत्यम्, अवयव अवयवी भावसम्बन्धः। एवं देवदत्तस्य धनं स्वामी, सत्यम्। इदानीम् इकः एण्, इको एणचि, तत्र इकः एण् इत्यत्र कः सम्बन्धः स्यात्? न गम्यते खलु? इकः एण् इक्सम्बन्धी एण् भवति, कीदृशः सम्बन्धः अत्र? न गम्यते, न ज्ञायते। अतः अत्र कः षष्ठ्यर्थः इति न ज्ञायते, तस्य स्पष्टार्थं स्पष्टतां कल्पयितुं किम् इदं सूत्रं प्रवर्तते। षष्ठी स्थाने योग, अत्र सम्बन्धः नियतः नास्ति, अयमेव सम्बन्धः इति नियतः नास्ति, अतः अनियतयोगा वर्तते अत्र षष्ठी। इकः इत्यत्र या षष्ठी सा अनियतयोगा वर्तते, सा इदानीं स्थाने योगा भवति इत्यर्थः। स्थाने इति पदेन सह युक्ता भवति इति सम्बद्धा भवति इत्यर्थः। परिभाषेयं योगनियमार्थ इति उक्तम्। योगनियमार्थ परिभाषेयं योगनियमार्थ, योगो नाम सम्बन्धः। लोके 100 षष्ट्यर्थाः स्वस्वामिभावादयः यावन्तो वा इति हि श्रूयते। इह शास्त्रे क्वचित् षष्ट्याः अर्थः अनिर्धारितो भवति, एवं वा? इको यणचि इत्यादिषु, अस्तेर्भूः इत्यादिषु, भ्रुवोवचिः इत्यादिषु, तद्यथा एजैघ्रस्वादेशे अत्रापि। अत्र एचः इक् इत्युक्ते सम्बन्धनिर्णयः नास्ति, न शक्यते कल्पयितुम्, उच्यते षष्ठी। कः सम्बन्धः इति कल्पयितुं न शक्यते, तथापि सूत्रकारेण किमुक्तम्? एचः इति षष्ठ्यन्तं पदं प्रयुक्तम्। तर्हि एवम् अनियतयोग अनिर्धारितः सम्बन्धविशेषः यस्याः सा या श्रूयते, तत्र योगनियमार्थं सम्बन्धनियमार्थम् इदं परिभाषासूत्रं प्रवर्तते। अवगतं वा? एतावत्पर्यन्तं यदुक्तं तदेव लिखितम्। एवं च इदानीं पुनः वृत्तिं पश्यामः। तत्र किमस्ति? स्थाने योगस्य निमित्तभूते सति सा प्रतिपत्तव्या। स्थाने योगस्य निमित्तभूते सति सा प्रतिपत्तव्या। स्थानशब्दश्च प्रसङ्गवाची, यथा दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति वाक्यम् उच्यते। तत्र स्थाने इति शब्दस्य कः अर्थः? दर्भाणां प्रसङ्गे इत्यर्थः। अवगतं वा? स्थानशब्दस्य कः अर्थः? स्थाने योगा इति उच्यते खलु? षष्ठी स्थाने योगा इति उच्यते। स्थानं नाम किं? प्रसङ्गः इत्यर्थः। प्रसङ्गः। इदानीम् इको यणचि इति सूत्रं वर्तते, अस्तु वा? इको यणचि किं सूत्रार्थः कः? इकः स्थाने यण् स्यात् अचिपरे, अचिपरे इकः स्थाने यण् स्यात्। कः अर्थः इत्युक्ते इक् प्रसङ्गे,
इग्वर्णानाम् उच्चारणप्रसङ्गे एण्वर्णाः प्रयोक्तव्याः इत्यर्थः। स्थानशब्दस्य प्रसङ्गः इति कथमर्थः इति चेत् तत्र मीमांसावाक्यं दर्शयति। दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यत्र स्थाने शब्दस्य यथा प्रसङ्गः इत्यर्थः स एव अर्थः अत्रापि स्वीकार्यः इति। अवगतं वा? स्थानशब्दश्च प्रसङ्गवाची यथा दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति दर्भाणां प्रसङ्गे इति गम्यते। एवम् अत्रापि एवम् इहापि अस्तेः स्थाने इत्युक्ते अस्तेः प्रसङ्गे आर्धधातुकविषये अस्धातोः प्रसङ्गे भूर्भवति। भूशब्दः भूधातुः प्रयोक्तव्यः इति। भू इति शब्दः प्रयोक्तव्यः इति। अवगतं वा? अस्तेः स्थाने स्थाने नाम प्रसङ्गे भूर्भवति भविता भवितुं भवितव्यम् इत्युक्ते इदं सूत्रं पूर्वमेकं वर्तते तम् अपसृत्य अन्यत् प्रवर्तते इति न। अपसार्य अथवा अपसृत्य एवं प्रवर्तते इति न। तस्य प्रयोगः अपवादसूत्रं नास्ति इति वा? न तथा न। यत् प्रयुक्तं वर्तते पूर्वमेव तस्य अपसरणम् अनेन सूत्रेण न भवति। जो पहले ही उपयुक्त हो चुका है उसका अपसरण ये नहीं करेगा। उसके प्रयोग करते वक्त क्या होगा? आदेश बैठ जाएगा। असधातोः प्रयोग विषये एव किं भवति? भू इति भवति। अवगतं वा? प्रसंगे इत्युक्ते अपसरण का नहीं अर्थ। एवं एवं दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति वाक्यम् एकं वर्तते। तत्र मीमांसा वाक्यमिदम् अथवा यागशालायां दर्भाणां प्रसंगे नाम यदि दर्भाः न सन्ति, दर्भाः इत्युक्ते तृणविशेषः, तो तेषां तत्र यदा पात्राणां तत्र उपस्थानं भवति तत्र तस्य अधस्तात् पात्रप्रसारणस्य अवसरे तत्र आदौ तावत् दर्भप्रस्तारः भवेत्। दर्भ ये जो घास है इसको बिछाते हैं, उसके ऊपर पात्रों को एक एक करके रखते हैं। हाँ, तो यदि दर्भाणाम् अभावः अस्ति तदा किं भवति? दर्भाः प्रयोक्तव्ये। दर्भाणां प्रसंगे यदि दर्भाः न सन्ति तर्हि शरनामकानां तृणानां प्रस्तरणं कुर्यात् इत्यर्थः। दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यस्य कः अर्थः? दर्भाणाम् अभावे तेषां च प्रसंगे प्रसंगः अस्ति दर्भाणां, परन्तु ते इदानीं न सन्ति। तत्प्रसंगे दर्भाणां प्रसंगे केषां प्रस्तरणं कर्तव्यं? वस्त्रस्य वा अथवा अन्यस्य काष्ठस्य वा इति चेत् न, शराणां प्रस्तरणं कर्तव्यम् इत्युच्यते। अवगतं वा? इत्युक्ते दर्भान् अपसृत्य शराणां प्रस्तारः क्रियते वा? दर्भों को हटाकर शरों का प्रस्तार कर रहे हैं क्या? नहीं। तो अपसरणं नास्ति खलु? परन्तु तेषां प्रसंगः आसीत्। यदि दर्भाः एव सन्ति तर्हि दर्भाणामेव प्रस्तरणं भवति। दर्भाः न सन्ति इति कारणेन तेषां प्रसंगे शराणां प्रस्तारः भवति। एवं अस्तेः प्रसंगे इत्युक्ते अस्तेः प्रयोगः नास्ति। यदि प्रयुक्तः स्यात् तर्हि प्रसंगः नास्ति, प्रयुक्तः एव अस्ति खलु? अस्तेः प्रसंगे इत्युक्ते असधातोः प्रयोगविषये यदा बुद्धिर्भवति, असधातुः मया प्रयोक्तव्यः इति यदा बुद्धिर्भवति तदा एव भू इति प्रयोगः करणीयः। विवक्षा इति कथितुं न शक्यते वा महोदय? एवमेव, तदेव तदेव तदेव
बुद्धौ एव भवति। आदेशः इत्युक्ते एकस्य अपसरणम् अन्यस्य तत्स्थाने प्रवेशः इति तथा नास्ति। पूर्वमेव तत् न प्रवर्तते इत्यर्थः। सूचयितुम् इदम् अथवा अयम् आदेशः किं स्थानिकः इति सूचयितुं स्थानिनिर्देशः क्रियते केवलम्। अवगतं वा? आम्। अयं भविता इति उच्यते भवतः। भविता इति पदं किं स्थानिकम् इति चेत् अस्धातोः स्थाने इदं भू आदेशः अयं भू आदेशः इति स्थानिसूचनं कर्तुमेव अस्धातोः प्रयोगः भवति। वस्तुतः साक्षात् भविता इत्येव प्रयोगः। परम् अयं भू आदेशः किं स्थानिकः इति जिज्ञासायाम् अयम् अस्तेः भूः इति उच्यते। अस्धातुस्थानिकः अयं भू आदेशः। अवगतं वा? आम्। नाम अस् इत्यस्य यदा प्रसङ्गः अस्ति तथा भू इति आदेशः भवति। हाँ, भू इत्येव प्रयोक्तव्यः इति आदेशः इत्युक्ते तस्यैव साक्षात् असधातुम् अपसृत्य भूधातुः प्रयोक्तव्यः। नाम बुद्धौ एव बुद्धौ एव एवं करणीयम्। अस्बुद्धिप्रसङ्गे भूबुद्धिः प्रयोक्तव्यः। भूबुद्धिः साधु इति। अस्बुद्धिप्रसङ्गे भू इति बुद्धिः साधु इति। अवगतं वा? आम् आम्। एवं भ्रुवः प्रसङ्गे वचिर्भवति वक्ता वक्तुं वक्तव्यम्। अत्र ब्रुवो वचिः इति सूत्रं स्मर्यते वा? ब्रुवो वचिः इति एकं सूत्रं वर्तते। ब्रू इत्यस्य स्थाने ब्रुञ् इति धातोः वच् इति आदेशः भवति आर्धातुकविषये। ब्रूते इति लट्लकारे, वक्ता इति लुट्लकारे। वक्ता वक्तुं वक्तव्यम्। अवगतं वा? आम्। बहवो हि षष्ठ्यर्थाः सुस्वामी अंतर अनंतर समीप समूह विकार अवयवाद्याः। तत्र यावन्तः शब्दे सम्भवन्ति तेषु सर्वेषु प्राप्तेषु नियमः क्रियते। इदानीम् अस्तेः भू इत्युक्ते समीपः अपि अर्थः कर्तुं शक्यते खलु? अस्ते समीपं भू वक्तुं शक्यते खलु? अस्तेरनन्तरं भू इत्यपि वक्तुं शक्यते खलु? एवम् अनियमे प्राप्ते तत्र शब्दे यावन्तः सम्भवन्ति षष्ट्यर्थाः तेषां सर्वेषां प्राप्ते तेषु सर्वेषु प्राप्तेषु नियमः क्रियते। स्थाने योगा इति वदेत्। स्थानसम्बन्धयुक्ता भवति न तु अन्यसम्बन्धयुगा इति। अन्यसम्बन्धः नास्ति, अत्र केवलं स्थानशब्दस्य स्थाने सम्बन्धः भवति, अन्यसम्बन्धः नास्ति। समीप अनन्तर इत्यादि सम्बन्धाः न भवन्ति। अवगतं वा? आम्। षष्ठी स्थाने योग इत्यत्र अत्र वृत्तिकारः चिन्तयति स्थाने योग अस्याः इति। स्थाने योगो अस्याः इति अयं बहुव्रीहि समासः, विधिकरणबहुव्रीहि। विधिकरणो बहुव्रीहि। तत्र स्थानयोग इति खलु स्यात्। स्थाने योग इति कथम् इति चेत् निपातनात्, अत एव च निपातनात् च सप्तम्याः अलुक्। षष्ठीस्थाने योग इति सूत्रं। तत्र स्थाने योग इति एकं पदं, परन्तु तत्र विभक्तेः श्रवणं कथं भवति इति चेत् विभक्तेः श्रवणं निपातनात् अलुक् भवति। विभक्तेः श्रवणम् अत एव भवति यतः अत्र निपातनात् सप्तम्याः अलुक्। निपातनविधायकं सूत्रमस्ति वा इति चेत् किमपि नास्ति, इदमेव सूत्रम्। स्थाने योग, अत्र स्थाने निपातनं नाम किं महोदय? अत्र
निपातनं गिरिजाना आके गिरना नाम इत्युक्ते किमपि विशिष्टं सूत्रं नास्ति यस्य रूपसम्पत् विशिष्टं सूत्रं नास्ति उदाहरणार्थं गच्छति इति रूपसिद्ध्यर्थं सूत्राणि सन्ति खलु तथा किमपि सूत्रं नास्ति स्थाने योगा इति रूपसम्पादनार्थं तथापि तस्य शब्दस्य प्रयोगः अस्ति लोके लोके नास्ति अत्र तावत् सूत्रकाराः एवं प्रयुङ्क्ते स्थाने योगा इति यस्य कृते सूत्रं नास्ति सप्तम्याः अलुक् कुत्र अस्ति अलुक् प्रकरणम् इति एकं वर्तते प्रकरणं पूर्वं तत्र षष्ठाध्यायस्य तृतीयपादं पश्यन्तु एकवारम् अलुगुत्तरपदे इति सूत्रमेकं वर्तते आदौ आदिमं सूत्रम् अलुगुत्तरपदे 6.3 प्रथममेव आदिमं सूत्रम् उत्तरपदे परतः अलुग् भवति इति स्थाने योगा इति पदं षष्ठी स्थाने योगा योगा इति पदम् उत्तरपदम् उत्तरपदे परतः अलुग् भवति केषाम् अलुग् भवति अग्रे सूत्राणि सन्ति पञ्चम्याः अलुग् भवति पञ्चम्याः स्तोकादिभ्यः उदाहरणार्थं स्तोकान्मुक्तः इति एकं वाक्यं स्तोकान्मुक्तः उच्यताम् जो स्थाने योगास्याः इति व्यधिकरणे बहुव्रीहिः ये मुझे समझ में नहीं आया सामान्यतः बहुव्रीहि समासः कीदृशः भवति समानाधिकरणो भवति खलु उदाहरणार्थं लम्बोदरः अत्र बहुव्रीहि समासः खलु विग्रहवाक्यं किम् अस्य लम्बोदरः लम्बः उदरः यस्य लम्बः उदरः उदरं वा उदरं लम्बम् उदरं यस्य अत्र यत् उदरपदेन उच्यते तदेव लम्बपदेनापि उच्यते खलु लम्बत्वम् उदरत्वं कुत्र वर्तते एकत्रैव वर्तते खलु यदेव यस्यैव लम्बता स एव उदरतापि खलु सा एव उदरतापि खलु इत्युक्ते अन्यं स्थानं नास्ति अतः समानाधिकरणः अधिकरणो नाम आधारः आधारः समानः वर्तते एवं भवति सर्वत्र बहुव्रीहि समासे समानाधिकरण बहुव्रीहिः क्वचित् बहुव्रीहिः एवमपि वर्तते यत्र अधिकरणं समानं नास्ति यथा चक्रपाणिः कंठे कालः चक्रपाणिः एषु यदेव अथवा य एव पाणिः स एव चक्रं तदेव चक्रमपि अस्ति वा चक्रपाणिः कस्य नाम कृष्णस्य नाम चक्रपाणिः इदानीं चक्रपदस्य कः अर्थः आयुधविशेषः कश्चित् चक्रमिति कश्चित् आयुधः पाणिः इत्यस्य कः अर्थः हस्तः इदानीं चक्रः भिन्नः अथवा चक्रं भिन्नं पाणिः भिन्नः खलु समानं नास्ति यथा लम्बः उदरः इत्यत्र यथा आसीत् तथा अस्ति वा अत्र यदेव चक्रं स एव च पाणिः इति वक्तुं शक्यते वा न शक्यते तर्हि कथं व्याख्यानं करणीयम् अस्य विग्रहवाक्यं कथम् इति चेत् यस्य पाणौ चक्रः वर्तते अथवा चक्रं वर्तते खलु पाणौ चक्रं यस्य विद्यते सः चक्रपाणिः इत्युक्ते अधिकरणं समानम् अस्ति वा नास्ति व्यधिकरणम् इति उच्यते बहुव्रीहि समासः तादृशाः सन्ति यत्र समानाधिकरणं नास्ति
क्वचित् विधिकरणोऽपि वर्तते समासे बहुव्रीहिसमासे। एवम् अत्रापि स्थानः अथवा स्थानं योगः अस्य इति नोक्तं। स्थाने योगः अस्य यस्य सम्बन्धः स्थाने वर्तते, स्थानविषये वर्तते अथवा प्रसङ्गविषये वर्तते। यस्य सम्बन्धः स्थाने नाम प्रसङ्गे यस्य विद्यते सा षष्ठी स्थाने योगः इति उच्यते। इदानीं स्थाने योगः इति कथं समासः, कथं बहुव्रीहिः? सामान्यतः बहुव्रीहिसमासः समानाधिकरणः भवति खलु इति चेत् क्वचित् विधिकरणोऽपि दृष्टः। अतः अत्र विधिकरणबहुव्रीहिः इत्युच्यते। भवतो नाम विधिकरणो बहुव्रीहिः। तत्र सप्तम्याः श्रवणं कथं? सप्तम्याः श्रवणम् इदानीं पाणौ चक्रं यस्य इति चक्रपाणिः इति खलु उच्यते। चक्रपाणौ इति अस्ति वा? नास्ति खलु? नास्ति। विग्रहवाक्ये पाणिशब्दस्य अनन्तरं सप्तमी विभक्तिः श्रूयते खलु? पाणौ चक्रं यस्य इति चक्रपाणिः। इदानीं समस्तपदे तावत् सप्तमीविभक्तेः श्रवणं नास्ति। एवम् अत्रापि समस्तपदे स्थाने योगो अस्याः इति स्थानयोगा इति खलु स्यात्। स्थाने योगा इति कथम् इति पृच्छति। तस्य समाधानमुच्यते अस्मादेव निपातनात्। अस्मिन् सूत्रे सूत्रकारः एवं वदति तर्हि तत् तथैव अङ्गीकार्यं निपातनं कृतम् इति मन्यामहे। सप्तम्याः अलुक् यदस्ति तत् अलुक् विधानं केनापि सूत्रेण विहितं नास्ति। तर्हि सूत्रकारस्य वचनमेव प्रमाणम्। अत्र लुग् नास्ति, अयं शब्दः एवमेव प्रयोक्तव्यः इति। अवगतम्। अत एव निपातनाच्च सप्तम्याः अलुक् इति। अवगतं वा? आम्। षष्ठी स्थाने योग सम्पन्नम् इदं सूत्रम्।